श्री शिवानंद लहरी 46th श्लोक। आकीर्णे नखराजिकान्ति विभवैः आकीर्णे नखराजिकान्ति विभवैः उद्यत सुधा वैभवैः उद्यत सुधा वैभवैः आकीर्णे नखराजिकान्ति विभवैः उद्यत सुधा वैभवैः आधौ तेऽपि च पद्मरागललिते आधौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते हंसव्रजैराश्रिते आधौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते नित्यं भक्तिवधूगणैश्च रहसि नित्यं भक्तिवधूगणैश्च रहसि स्वेच्छाविहारं कुरु स्वेच्छाविहारं कुरु नित्यं भक्तिवधूगणैश्च रहसि स्वेच्छाविहारं कुरु स्थित्वा मानसराजहंस गिरिजानाथाङ्घ्रिसौधान्तरे स्थित्वा मानसराजहंस गिरिजानाथाङ्घ्रिसौधान्तरे स्थित्वा मानसराजहंस गिरिजानाथाङ्घ्रिसौधान्तरे आकीर्णे नखराजिकान्ति विभवैः उद्यत्सुधा वैभवैः आधौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते नित्यं भक्तिवधूगणैश्च रहसि स्वेच्छाविहारं कुरु स्थित्वा मानसराजहंस गिरिजानाथाङ्घ्रिसौधान्तरे आकीर्णे नखराजिकान्ति विभवैः उद्यत्सुधा वैभवैः आधौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते नित्यं भक्तिवधूगणैश्च रहसि स्वेच्छाविहारं कुरु स्थित्वा मानसराजहंस गिरिजानाथाङ्घ्रिसौधान्तरे। नेक्स्ट शम्भुध्यान वसंत संगिनी हृदा रामे घजीर्णच्छदाः। We have to chant this line without taking breath in the middle. शम्भुध्यान वसंत संगिनी हृदा रामे घजीर्णच्छदाः शम्भुध्यान वसंत संगिनी हृदा रामे घजीर्णच्छदाः स्रस्ता भक्तिलताच्छटा विलसिताः स्रस्ता भक्तिलताच्छटा विलसिताः स्रस्ता भक्तिलताच्छटा विलसिताः पुण्यप्रवालश्रिताः पुण्यप्रवालश्रिताः दीप्यन्ते
गुणकोरका जपवचः पुष्पाणि जपवचः पुष्पाणि सद्वासना दीप्यन्ते गुणकोरका जपवचः पुष्पाणि सद्वासना दीप्यन्ते गुणकोरका जपवचः पुष्पाणि सद्वासना ज्ञानानन्द सुधामरन्द लहरी ज्ञानानन्द सुधामरन्द लहरी संवित् फलाभ्युन्नतिः संवित् फलाभ्युन्नतिः ज्ञानानन्द सुधामरन्द लहरी संवित् फलाभ्युन्नतिः शम्भुध्यानवसन्तसङ्गिनि हृदारामे घजीर्णच्छदाः स्रस्ता भक्तिलताच्छटा विलसिताः पुण्यप्रवालश्रिताः दीप्यन्ते गुणकोरका जपवचः पुष्पाणि सद्वासना ज्ञानानन्द सुधामरन्द लहरी संवित् फलाभ्युन्नतिः शम्भुध्यानवसन्तसङ्गिनि हृदारामे घजीर्णच्छदाः स्रस्ता भक्तिलताच्छटा विलसिताः पुण्यप्रवालश्रिताः दीप्यन्ते गुणकोरका जपवचः पुष्पाणि सद्वासना ज्ञानानन्द सुधामरन्द लहरी संवित् फलाभ्युन्नतिः। नेक्स्ट नित्यानन्दरसालयम् सुरमुनिस्वान्ताम्बुजाताश्रयम्। We have to chant all the 4 lines of this 48th shloka without taking breath in the middle. Let us practice. Nityanandarasalayam Suramuniswantambujatashrayam. Nityanandarasalayam Suramuniswantambujatashrayam. Swachham sadvija sevitam kalushahrit satvasana vishkrutam. Swachham sadvija sevitam kalushahrit satvasana vishkrutam. Swachham sadvija sevitam kalushahrit satvasana vishkrutam. Shambhudhyana sarovaram vraja manoham savatam sasthitam. Shambhudhyana sarovaram vraja manoham savatam sasthiram. Shambhudhyana sarovaram vrajamanoham savatam sasthiram. Kim kshudrashraya valvala brahmana sanjata shramam prapsyasi. Kim kshudrashraya valvala brahmana sanjata shramam prapsyasi. Kim kshudrashraya palvala brahmana sanjata shramam prapsyasi. Nityananda rasalayam
सुरमुनिस्वान्ताम्बुजाताश्रयम् स्वच्छं सद्विजसेवितं खलु सहृत् सत्त्वासनाविष्कृतम् शम्भुद्यानसरोवरं व्रजमनोहं सावतं सस्थिरम् किं क्षुद्राश्रयपल्वलभ्रमणसञ्जातश्रमं प्राप्स्यसि नित्यानन्दरसालयं सुरमुनिस्वान्ताम्बुजाताश्रयम् स्वच्छं सद्विजसेवितं खलु सहृत् सत्त्वासनाविष्कृतम् शम्भुद्यानसरोवरं व्रजमनोहं सावतं सस्थिरम् किं क्षुद्राश्रयपल्वलभ्रमणसञ्जातश्रमं प्राप्स्यसि। नेक्स्ट आनन्दामृतपूरिता हर पदाम्भोजालवालोद्यता आनन्दामृतपूरिता हरपदाम्भोजालवालोद्यता आनन्दामृतपूरिता हरपदाम्भोजालवालोद्यता स्थैर्योपघ्नमुपेत्य भक्तिलतिका स्थैर्योपघ्नमुपेत्य भक्तिलतिका शाखोपशाखान्विता शाखोपशाखान्विता स्थैर्योपघ्नमुपेत्य भक्तिलतिका शाखोपशाखान्विता उच्चैर्मानसकायमानपटलीम् उच्चैर्मानसकायमानपटलीम् आक्रम्य निष्कल्मषा आक्रम्य निष्कल्मषा उच्चैर्मानसकायमानपटलीम् आक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता सत्कर्म संवर्धिता नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता आनन्दामृतपूरिता हरपदाम्भोजालवालोद्यता स्थैर्योपघ्नमुपेत्य भक्तिलतिका शाखोपशाखान्विता उच्चैर्मानसकायमानपटलीम् आक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता आनन्दामृतपूरिता हरपदाम्भोजालवालोद्यता स्थैर्योपघ्नमुपेत्य भक्तिलतिका शाखोपशाखान्विता उच्चैर्मानसकायमानपटलीम् आक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता। नेक्स्ट सन्ध्यारम्भ विजृम्भितं श्रुतिशिरस्तानान्तरा
सन्ध्यारम्भविजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितम् सन्ध्यारम्भविजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितम् सप्रेम भ्रमराभिराममसकृत् सप्रेम भ्रमराभिराममसकृत् सद्वासनाविष्कृतम् सद्वासनाविष्कृतम् सप्रेम भ्रमराभिराममसकृत् सद्वासनाविष्कृतम् भोगेन्द्राभरणम् समस्त सुमनः पूज्यम् गुणाविष्कृतम् भोगेन्द्राभरणम् समस्त सुमनः पूज्यम् गुणाविष्कृतम् भोगेन्द्राभरणम् समस्त सुमनः पूज्यम् गुणाविष्कृतम् सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गम् शिवालिङ्गितम् सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गम् शिवालिङ्गितम् सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गम् शिवालिङ्गितम् सन्ध्यारम्भविजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितम् सप्रेम भ्रमराभिराममसकृत् सद्वासनाशोभितम् भोगेन्द्राभरणम् समस्तसुमनः पूज्यम् गुणाविष्कृतम् सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गम् शिवालिङ्गितम् सन्ध्यारम्भविजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितम् सप्रेम भ्रमराभिराममसकृत् सद्वासनाशोभितम् भोगेन्द्राभरणम् समस्तसुमनः पूज्यम् गुणाविष्कृतम् सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गम् शिवालिङ्गितम्. Let us practice. आकीर्णेन खराजिकान्तिविभवैः उद्यत्सुधावैभवैः आधौ तेऽपि च पद्मरागललिते हंसौरजैराश्रिते नित्यं भक्तिवधूगणैश्च रहसि स्वेच्छाविहारं कुरु स्थित्वा मानसराजहंसगिरिजानाथाङ्घ्रिसौधान्तरे शम्भुध्यानवसन्तसङ्गिनि हृदारामे गजेर्णच्छदाः स्रस्ता भक्तिलताच्छटा विलसिताः पुण्यप्रवालश्रिताः दीप्यन्ते गुणकोरकाजपवचः पुष्पाणि सर्वासना ज्ञानानन्दसुधामरन्दलहरी संवित्फलाभ्युन्नतिः नित्यानन्दरसालयं सुरमुनिस्वान्ताम्बुजाताश्रयम् स्वच्छं सच्चिदानन्दघनं
द्विजसेवितं खलु सहृत् सद्वासनाविष्कृतम् शम्भुध्यानसरोवरं व्रजमनोहं सावतं सस्थिरम् किं क्षुद्राश्रयपल्वलभ्रमणसञ्जातश्रमं प्राप्स्यसि आनन्दामृतपूरिता हरपदाम्भोजालवालोद्यता स्थैर्योपघ्नमुपेत्य भक्तिलतिका शाखोपशाखान्विता उच्चैर्मानसकायमानपटलीम् आक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता सन्ध्यारम्भ विजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितम् सप्रेम भ्रमराभिराममसकृत् सद्वासनाशोभितम् भोगेन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतम् सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गं शिवालिङ्गितम्।